अस्मत् श्री गुरुचरणारविन्दाभ्यां नमो नमः। श्रीरामचन्द्रपरब्रह्मणे नमो नमः। चूडामणीकृतविधुः वलयीकृतवासुकिः भवो भवतु भव्याय लीलाताण्डवपण्डितः। इदानीम् अद्य अस्माकं चिन्तनविषयः वायुनिरूपणं। वायुः अस्माभिः तर्कसङ्ग्रहे दृष्टमेव। रूपरहितस्पर्शवान् वायुः रूपरहितस्पर्शवत्वं वायोः लक्षणम् इति अस्माभिः पठितमासीत्। अत्र किञ्चित् किम् अन्यद् वदति अधिकरूपेण इति पश्यामः। अपाकजोऽनुष्णासीतस्पर्शस्तु पवने मतः। पवने वायु अपाकजः अनुष्ण असीतः। अपाकजः इत्युक्ते यत्र पाकः न भवति तत्र अपाकः, अपाकेन जायते इति अपाकजः। अपाकजः स्पर्शः वर्तते वायुः। कीदृशः स्पर्शः? अनुष्णः न उष्णः, उष्णस्पर्शः नास्ति। अशीतः न शीतस्पर्शः तत्र वर्तते। तादृशस्पर्शवान् अपाकजः अनुष्णः अशीतः स्पर्शवान् भवति वायुः इति। अपाकज अनुष्ण अशीतस्पर्शवत्वं वायोः लक्षणम् इत्यपि वक्तुं शक्यते। वायुं निरूपयति अपाकजः इति। अपाकजः इति किमर्थं वक्तव्यं? स्पर्शवत्वं वायोः लक्षणम् इति अस्माभिः पठितमेव खलु। अपाकजमादिकं किमर्थम् अन्यत् गुरुभूतमेव अन्यत्र एकः पदः अधिकतया अस्माभिः स्मर्तव्यमेव भवति खलु। इत्युक्ते अपाकजः इति किमर्थं वक्तम् इत्युक्ते स्पर्शः अपाकजः अनुष्णः अनुष्णाशीतस्पर्शः स्पर्शवत्वं केवलं स्पर्शवत्वं वायोः लक्षणं वदामः इति चेत् स्पर्शः पृथिव्यामपि वर्तते, जले अपि वर्तते, तेजसि अपि वर्तते। तत्र सर्वत्र अतिव्याप्तिः भवति खलु। केवलं स्पर्शवत्वं वायोः लक्षणं वदामः। यतः तदेव अस्माभिः पठितमपि आसीत्। जले शीतस्पर्शः वर्तते, तेजसि उष्णस्पर्शः वर्तते, पृथिव्याम् अनुष्ण अशीतस्पर्शः वर्तते इत्येव पठितमासीत् अस्माभिः। एवमेव वायुः अपि अनुष्ण अशीतस्पर्शः वर्तते इति वदति चेत् तद् पृथिव्याम् अतिव्याप्तिः भवति खलु। तत्रापि वर्तते खलु। भवतां लक्षणं तत्र प्रविशति खलु अतिव्याप्तिः इति पूर्वपक्षस्य वादः भवेत्। अतः एव उक्तम् अपाकजः इति। पृथिव्यां तु स्पर्शः, पाकजः स्पर्शः एव भवति। पाकेन विना तत्र स्पर्शत्वं नास्ति। तत्र अनुष्ण अशीतस्पर्शः एव पृथिव्यामपि न उष्णः न शीतः स्पर्शः तत्र वर्तते। अनुष्ण अशीतस्पर्शः एव पृथिव्यामपि वर्तते, किन्तु तत्र पाकजः पाकेन सम्भवति स्पर्शः। अतः अपाकजः अनुष्णशीतस्पर्शः। अपाकजः इति किमर्थम् उक्तम् इत्युक्ते पृथिव्याम् अनुष्ण अशीतस्पर्शस्य पृथिव्यामपि सत्त्वात् उक्तम् अपाकज इति। तत्र अतिव्याप्तिः न स्यात् इति कारणात् अपाकजः इति भवतु। अपाकजस्पर्शः इत्येव वदामः चेत् किं भवति? किमर्थम् अनुष्ण अशीतस्पर्शवत्वं सर्वमपि वक्तव्यम् इत्युक्ते अपाकजस्पर्शः जले अपि वर्तते, अपाकजस्पर्शः तेजसि अपि वर्तते। तत्रापि वर्तते खलु अपाकजस्पर्शः। तत्र अतिव्याप्तिः स्यात्। अत एव अपाकजः अनुष्ण अशीतस्पर्शः। यतः जले शीतस्पर्शः एव वर्तते, अशीतस्पर्शः नास्ति। तेजसि उष्णस्पर्शः एव वर्तते, अनुष्णस्पर्शः नास्ति। अतः तेषु अतिव्याप्तिवारणाय उक्तम् अनुष्ण अशीतम्। अनुष्ण अशीतं जले तेजसि च अतिव्याप्तिवारणाय अपाकजम् इति पदं पृथिव्याम् अतिव्याप्तिवारणाय च उक्तम् आसीत्। एतेन वायवीयः विजातीयस्पर्शः दर्शितः। एवम् उक्तत्वेन वायवीयः स्पर्शः, वायौ यत् स्पर्शः वर्तते सः विजातीयः एव। पृथिव्यां वर्तते चेत् पाकजस्पर्शः, जले वर्तते चेत् शीतस्पर्शः, यदि तेजसि वर्तते चेत् उष्णस्पर्शः, वायौ तु अपाकजः अनुष्णः अशीतः स्पर्शः एव वर्तते। तज्जनकतावच्छेदकं वायुत्वम् इति अर्थः। तज्जनकतावच्छेदकं वायुत्वम् इति। अत्रापि यदा अस्माभिः सर्वस्थलेषु उक्तम् आसीत् तदैव किं वदामः? समवायसम्बन्धावच्छिन्न अपाकज अनुष्णशीतस्पर्शत्वावच्छिन्न कार्यतानिरूपित तादात्म्यसम्बन्धावच्छिन्न कारणता कुत्र सिद्ध्यति? अनित्यवायो जन्यवायो सिद्ध्यति। तादृशजन्यवायुनिष्ठ समवायसम्बन्धावच्छिन्न
जन्य वायुत्वावच्छिन्न कार्यता निरूपित कारणतावान् तादात्म्यसम्बन्ध अवच्छिन्न कारणतावान् तत्र परमाणु वायुपरमाणु वायुत्वजातिः एवं सिद्ध्यति। तिर्यग्गमनवानेशः ज्ञेयः स्पर्शादिलिङ्गकः पूर्ववन् नित्यताद्युक्तं देहव्यापि त्वगिन्द्रियम्। एषः इत्युक्ते एषः वायुः तिर्यग्गमनवान्। तिर्यग्गमनं च एवं गच्छति, न तु उपरि अधः गच्छति। तिर्यग्गमने यदा मृगाणां शरीरं वर्तते खलु तदेव तिर्यग्गमन, अतएव तिर्यग्जाति इति उच्यन्ते। तिर्यग्गमनवान् एषः भवति। स्पर्शादिलिङ्गकः, लिङ्गकः इत्युक्ते चिह्नः। वायुं कथम् अनुमीतुं शक्यते? रूपः तु नास्ति, कथम् अनुमीयते इत्युक्ते कथम् अनुभूयते अनुमीयते च इत्युक्ते स्पर्शादिलिङ्गकः। स्पर्श आदिलिङ्गकः। आदिपदेन किं स्वीकरणीयं? धृति, शब्दं, कम्पनम् एतत् सर्वमपि स्वीकर्तुं शक्यते। तेषां चिह्न, तेषां यदि भवति चेत् चिह्नाः तदा वायुः वाति इति अस्माकम् अनुभवः भवति, अन्यथा अनुमीयते वै। पूर्ववन् नित्यताद्युक्तं, पूर्ववत् इत्युक्ते यदा पृथिव्याम् उक्तं, जले उक्तं, तेजसि उक्तं तदैव नित्यतादि उक्तं। नित्यता अनित्यता वायुरपि वर्तते। नित्यवायुः परमाणुः वर्तते, अनित्यवायुः जन्यवायुः जनकप्रभृतिः वर्तते इति। देहव्यापि त्वगिन्द्रियं तदेव तत्रापि मुक्तावल्याम् अत्रापि त्रिविधमेव उक्तं। देहेन्द्रियविषयभेदात् पुनः त्रिविधम् इत्येव उक्तम् आसीत्। अतः पूर्ववत् नित्यतादि, नित्यतादि इत्युक्ते नित्यता एव नास्ति, शरीरेन्द्रियविषयभेदात् त्रिविधं भवति इत्यपि वक्तुमेव नित्यतादि युक्तम् इति उक्तम् आसीत्। देहव्यापि त्वगिन्द्रियं, त्वगिन्द्रियं तु देहव्यापि, तस्याः इन्द्रियं किं भवति? त्वगिन्द्रियं। त्वक् तत् यदि वयं पार्थिव इन्द्रियं घ्राणं चिन्तयामः, एवमेव चिन्तयामः, इन्द्रियम् अन्तः अस्ति किन्तु एतदेव घ्राणेन्द्रियमिति, एतदेव चक्षुरेन्द्रियमिति, एतदेव श्रोत्रेन्द्रियमिति एवं वदामः। यदि जले वदामः रसनेन्द्रियम् अस्माभिः भवति, तेजसि वदामः चक्षुरेन्द्रियम् अस्माभिः भवति। किन्तु वायौ यः विशेषः इत्युक्ते आदेहं व्याप्य, आशरीरं व्याप्य तिष्ठति त्वक् इति, तदेव वायोः इन्द्रियं भवति। वायोः इन्द्रियं तदा त्वगिन्द्रियं, तत्तु सर्वं शरीरं व्याप्य तिष्ठति इति। एषः वायुः स्पर्शादिलिङ्गकः। वायुर्हि स्पर्श शब्द धृति कंपैः अनुमीयते। कथम् अनुमीयते? रूपः नास्ति खलु, प्रत्यक्षं न भवति, अनुमानेनैव साध्यः भवति। अतः अनुमीयते विजातीयस्पर्शेन। स्पर्शशब्दं दत्तं खलु, विजातीयस्पर्शं। वायुः वाति सति अन्यत् स्पर्शमेव अस्माभिः अनुभूयते। यदा वायुः न वाति चेत् तद् अन्यत् भवति। पृथिव्यां यत् स्पर्शः वर्तते तद् अन्यत् भवति, उष्णस्पर्शः तदन्यत् भवति, शीतस्पर्शः तदन्यत् भवति। वायुः वाति सति विजातीयस्पर्शः, विजातीयवर्गः अन्यत् स्पर्शः अस्माभिः अनुभूयते, तेन वायुः वाति इति अस्माभिः अनुमेतुं शक्यते। तदैव यदि शब्दः भवति, वायुः आगच्छति चेत्, यदा महावायुः आगच्छति तदा किञ्चित् शब्दः अतीव तीव्रः, तीव्रवायुः तु किञ्चित् शब्दमपि तीव्रम् आगच्छति। तदैव तेषां शब्देन विलक्षणशब्देन वायुः वाति सति यदा वृक्षाणां पत्राणां किञ्चित् मुर्मरा शब्दः आयते खलु, मर्मरा इति पत्राणि, तेषां विलक्षणशब्देन वायुः वाति इति अनुमीयते। तदैव धृत्या, तृणादीनां धृत्या, तृणादि वर्तते खलु, एवं वायुः वाति सति यद्यपि नमति किन्तु धार्यते। तृणादीनां न किञ्चिदपि तत्र बाधा भवति। धृत्या च शाखादीनां कम्पनेन च, वृक्षेषु शाखानां कम्पनेन च अनुमानात् अनुमीयते वायुः वाति च। यदा च वायुः न प्रत्यक्षः तदे अग्रे वक्ष्यते। वायुः किमर्थं न प्रत्यक्षः इति ग्रन्थकारः अग्रे वक्तुम् इच्छति, वदति। पूर्ववदिति, पूर्ववत् इत्युक्ते वायुः द्विविधः, नित्यः अनित्यश्च। परमाणुरूपः नित्यः, तदन्यः अनित्यः अवयवसमवेतश्च। परमाणुरूपः अवयवः भवति, जणुकादिप्रभृतिः अवयवी भवति,
अतः अवयवसंयोगश्च भवति इत्युक्तम्। सोऽपि त्रिविधः, वायुरपि त्रिविधः भवति। यदा सर्वत्र अस्माभिः दृष्टमेव वर्तते, शरीर इन्द्रियविषयभेदात्। शरीरम् इन्द्रियं विषयः इति भेदात् त्रिविधः वर्तते। तत्र शरीरम् अयोनिजं पिशाचादीनां, तत्र शरीरम् अयोनिजम् अयोनिजशरीरं केवलं पृथिव्यामेव अस्ति। अन्यत्र सर्वत्रापि अयोनिजशरीरमेव वर्तते। पृथिव्यामपि अयोनिजशरीरं वर्तते, किन्तु योनिजशरीरं पृथिवीं विहाय अन्यत्र कुत्रापि न भवति। इति तेज अस्माभिः दृष्टमेव खलु। जलीयं शरीरम् इति, जलीयं शरीरं वरुणलोके प्रसिद्धम् इति, तैजसीयशरीरम् आदित्यलोके प्रसिद्धमिति इत्यादि तु अस्माभिः पठितमेव आसीत्। अतः अयोनिजशरीरं ताद् केषां वर्तते? एतत् वायवीयशरीरम् इत्युक्ते पिशाचादीनां वर्तते। पिशाचादीनां वायवीयशरीरः एव वर्तते इति। परन्तु जलीय तेजस वायवीयशरीराणां तदा अस्माकम् एवं प्रश्नः भवति, यदि जलीयशरीरः इति उच्यते शरीरम् अस्माकम् उपभोगार्थं दीयते इत्युच्यते। शरीरं किमर्थं दत्तम् आसीत्? सुखदुःखादिकं भोगार्थमेव खलु शरीरं दत्तम् आसीत् सर्वेषां। तदा उक्तं चेत् जलीयशरीरे तदा तेन कथं पुण्यपापभोगाः सुखदुःखादिकं कथं भुञ्जते तैः? तदैव तेजसशरीरे कथं भवितुम् अर्हति? वायवीयशरीरे कथं भवितुम् अर्हति? तेषां तदा शरीरं किमर्थम् अस्ति? अन्यदा यदि उपभोगार्थं नास्ति चेत् तेषां शरीरं किमर्थं दत्तम् इत्युक्ते तैजसवायवीयशरीराणां पार्थिवभाग उपष्टम्भात् उपभोगक्षमत्वं। तत्रापि तेषां शरीरे अपि पार्थिवभागं पृथिवीत्वभागं किञ्चित् उपभोगक्षम उपष्टम्भात् इत्युक्ते सम्मिलितं भवति, उपष्टम्भं भवति, तत्र मिलितं भवति। तेनैव तत्र शरीरेपि भोगादिकम् उच्यते इति। जलादीनां प्राधान्यात् जलेयत्वादिकम् इति तदा पूर्वपक्षी वदति, तदा शरीरं जलीयमपि सर्वमपि तत्र पृथिवी अपि वर्तते, जलमपि वर्तते, वायुरपि वर्तते इत्युक्ते वायवीयशरीरमिति कथं वदनीयं? जलीयं शरीरं वदतु भवान्, पार्थिवशरीरमिति कथं वक्तव्यं? किमर्थं वक्तव्यं? जलीयं शरीरमिति या वायवीयशरीरं किमपि वक्तव्यं भवति चेत् तदा नास्ति। तदा उच्यते जलादीनां प्राधान्यात् जलीयत्वादिकम् इति। तत्र जलीयशरीरे यद्यपि शरीरे सर्वेषु शरीरे सर्वे वर्तन्ते चेत् अस्माकं शरीरे अपि जलं वर्तते, आकाशः वर्तते, वायुः वर्तते, तेजः वर्तते, सर्वमपि पृथिवीभागः वर्तते, सर्वमपि वर्तते। किन्तु अस्माकं शरीरे पृथिवीत्वभागः एव सम्पूर्णतया व्याप्तः। किञ्चित् भागः निमित्तकार्ये तत्र किञ्चित् वर्तते, तेषां निमित्तकारणता एव अस्माभिः वक्तव्यं। शरीरं पार्थिवशरीरे पृथिवीत्वमेव समवायिकारणेन भवति। तदैव जलीयशरीरे जलस्य एव प्राधान्यता। यद्यपि पार्थिवभाग उपष्टम्भः अस्ति, जलीयशरीरत्वस्य एव प्राधान्यता, जलमेव तत्र अधिकरूपेण वर्तते। अतः जलीयशरीरमेव तत्र स्वीकरणीयं। तत्र पार्थिवभागाः निमित्तकारणतया स्वीकर्तुं शक्यते। जलशरीरं जलमेव तत्र समवायसम्बन्धेन वर्तते इति स्वीकरणीयं। तदैव तेजसशरीरं यदि वदामः तत्र तेजसः प्राधान्यत्वात् तेजसमेव तत्र अधिकम् इति कारणात् तत्र समवायकारणतेन तेजस्त्वमेव स्वीकरणीयं भवति। पार्थिवभागाः यदि वर्तते, वायुभागाः यदि वर्तते, जलीयभागाः यदि वर्तन्ते चेत् तेषां निमित्तकारणता एव वक्तव्यम् अस्ति। अत्र वायोरपि एवमेव वक्तव्यम् अस्ति यत् वायवीयशरीरे वायोः एव प्राधान्यता। यद्यपि पृथिव्याभागाः उपष्टम्भरूपेण वर्तन्ते तत्र, तदापि वायोः एव प्राधान्यत्वात् तत्र वायवीयशरीरम् इत्येव वक्तव्यं भवति। तत्र पार्थिवभागं पृथिवीत्वं तत्र निमित्तकारणं भवति, वायुः एव समवायिकारणत्वेन सिद्ध्यति। तदा वायुः एवं समवायिकारणत्वेन सिद्ध्यति इत्युक्ते
वयं किं वदामः वायुपदसख्यता अवच्छेदकत्यापि वायुत्वजातिः सिद्धिः भवति किन्तु एवं रूप असमानाधिकरणस्पर्शसमानाधिकरणजातिमत्वं रस असमानसमानाधिकरण अनुष्णशीतस्पर्शसमानाधिकरणत्वम् एतत् सर्वमपि वायोः लक्षणं भवितुम् अर्हति गन्धसमानाधिकरण गन्ध असमानाधिकरण अनुष्णशीतस्पर्शत्वं वायोः लक्षणं रस असमानसमानाधिकरण अनुष्णशीतस्पर्शवत्वं वायोः लक्षणं भवति तदैव एवं सर्वमपि तत्र वक्तुं शक्यते वयं तत्र अत्रापि तत्र अनित्यवायुः सिद्ध्यति प्रथमं यदा अपाकज समवायसम्बन्धावच्छिन्न अनुष्ण अशीत समवायसम्बन्धावच्छिन्न अपाकज अनुष्ण अशीतस्पर्शत्वावच्छिन्न कार्यता निरूपित कारणता तादात्म्य संबंधावच्छिन्न कारणता कुत्र वर्तते इत्युक्ते अनित्यवायुः एव वर्तते तदा अनित्यवायुनिष्ठ समवायसम्बन्धावच्छिन्न वायु अवच्छिन्न तदा तत्रापि अनित्यवायुः इत्येव जन्यम् इत्यपि वक्तुं शक्यते जन्यवायुनिष्ठ कार्यता निरूपित तादात्म्य संबंधावच्छिन्न कारणता कुत्र वर्तते इत्युक्ते परमाणु वायुः वर्तते एवं वायुत्वजातिः अपि अत्रापि सिद्ध्यति इति उक्तं तदा शरीरव्यापकं स्पर्शग्राहकम् इन्द्रिय देहव्यापी इति विशेषः अत्र घ्राणम् इति उक्तं पार्थिवेन्द्रियं तद् एतत्पर्यन्तमेव अत्र अन्तः अतीन्द्रियं तिष्ठति चक्षुः अपि एवमेव तेजसः रूपम् इति तिष्ठति जलीयं रसमपि एवमेव तिष्ठति अत्र विशेषः किमस्ति इति चेत् तत्र विशेषः देहव्यापी यावत् देहं व्याप्य आशरीरं व्याप्य तिष्ठति त्वक् त्वचं विना शरीरः नास्ति खलु अतः एतदेव वायुशरीरे एतदेव अत्र विशेषं देह एतदेव वायोः इन्द्रियमिति वदामः वयं शरीरव्यापकं स्पर्शग्राहकम् इन्द्रियं तत् त्वक् स्पर्शग्राहकम् इन्द्रियं भवति तच्च वायवीयं रूपादिषु मध्ये स्पर्शस्यैव अभिव्यञ्जकत्वात् अङ्गसङ्गिसलिलशैत्य अभिव्यञ्जक व्यजनपवनवत् इति अत्रापि अनुमानेन एवं साध्यते शरीरम् इति पक्षः वायवीयम् इति साध्यः रूपादिषु मध्ये स्पर्शस्यैव अभिव्यञ्जकत्वात् इति हेतुः अङ्गसङ्गिसलिलशैत्य अभिव्यञ्जक व्यजनपवनवत् इति दृष्टान्तः इति स्वीकर्तुं शक्यते शरीरं वायवीयं यतः रूपादिषु मध्ये गुणादिषु मध्ये रूपादिषु मध्ये स्पर्शस्य एव अभिव्यञ्जकत्वं स्पर्शवत्वमेव वायोः स्वरूपं गुणं लक्षणं खलु अतः स्पर्शस्यैव अभिव्यञ्जकत्वात् यद्यपि रूपादिकं वर्तते सर्वं गुणाः अपि वर्तन्ते चेदपि वायौ तु स्पर्शस्य एव अभिव्यञ्जकत्वं वर्तते अतः तत् वायवीयं शरीरं सिद्ध्यति यदा दृष्टान्तमस्ति अङ्गसङ्गिसलिल यदा अङ्गे अस्माकम् अङ्गे सङ्गं सम्मिलितं भवति सलिलम् इत्युक्ते जलं यदा अस्मत् शरीरे यदि स्नानानन्तरं वा श्रमानन्तरं स्वेदः जायते तदनन्तरं वा तदा शैत्य अभिव्यञ्जक शैत्यं वायुः यद्यपि अनुष्णः अशीतः यदा अङ्गसङ्गिसलिलं वर्तते चेत् स्वेदानन्तरमपि स्नानानन्तरमपि अङ्गे सलिलं वर्तते चेत् वायुः वातिसति शैत्यम् अभिव्यञ्जकं भवति तदेव वायोः लक्षणम् अङ्गसङ्गिसलिलशैत्य अभिव्यञ्जक व्यजनपवनवत् यदा व्यजने वातिसति पवनः उद्भवति तदैव अस्माकमपि शरीरे यदि अङ्गसङ्गिसलिलेन सह यदि वायुः वाति चेत् किञ्चित् शैत्यम् अस्माभिः अनुभूयते एव तदेव वायोः लक्षणम् इति उक्तं प्राणादिस्तु महावायु पर्यन्तो विषयो मतः विषयः किम् इत्युक्ते प्राणादिः विषयः प्राणादिः जीवनार्थं मुख्यं खलु प्राणादिः आदिसर्जन प्राणापान उदान समान सर्वमपि ज्ञानादिकं सर्वमपि स्वीकर्तुं शक्यते एव प्राणादिस्तु प्राणादिवायुः तादृश
तत्प्रभृति महावायुपर्यन्तं महावायुः तादृशपर्यन्तं विषयः वायोः विषयः एव भवति। विषयं दर्शयति प्राणादिः इति। यद्यपि अनित्यः वायुः चतुर्विधः, अनित्यः वायुः चतुर्विधः इति उच्यते। अनित्यः वायुः इत्युक्ते कार्यरूपवायुः। सर्वत्र अस्माभिः त्रिविधमित्येव उक्तं खलु, शरीर इन्द्रिय विषयभेदात् इति। अत्र तु चतुर्विधः भवति, शरीर इन्द्रिय विषय प्राणभेदात्। प्राणः इत्यपि वर्तते वायुः, तस्य चतुर्विधः प्राणादिः इत्युक्तम् आकरे। आकरे इत्युक्ते निघण्टुषु, निघण्ट्वादौ तत्र उक्तम् आसीत् वायुः चतुर्विधः इति उक्तं। किन्तु अत्र मुक्तावल्यां किमर्थं त्रिविधम् इत्युक्ते तदापि संक्षेपात् अत्र त्रैविध्यम् उक्तं। संक्षेपेण वक्तुमेव त्रैविध्यम् उक्तम्, अन्यथा वायुः चतुर्विधः इति वक्तुं शक्यते। यतः चतुर्विधः इत्युक्ते प्राणः अपि तत्र युज्यते, अतः चतुर्विधः भवति। प्राणस्तु एक एव, हृदादि नानास्थानवशात् मुखनिर्गमनादि नानाक्रियावशात् च नानासंज्ञा लभते इति। प्राणः सर्वदा एकः एव भवति, तदापि हृदादि नानास्थान, हृदि वर्तते चेत् किञ्चित्, नाभ्यां वर्तते चेत् किञ्चित्, अपाने वर्तते चेत् किञ्चित्, गले वर्तते चेत् किञ्चित् इति नानास्थानवशात् यत्र यत्र वर्तते तत्तन्नामेन उपाधिभेदेन स्वीक्रियते। तदेव मुखनिर्गमनादि नानाक्रियावशात् च, मुखनिर्गमनं श्वासप्रक्रिया नानाक्रियावशात् च नानासंज्ञाम् उपाधिभेदेन लभते, किन्तु वायुः एकः एव इति उक्तम् आसीत्। धन्यवादाः। सर्वे सन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्।